सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। रोहिदासः गङ्गामातुः भक्तः। सः वाराणस्यां गङ्गाघट्टसमीपे एकत्र छिन्नपादरक्षाणां सीवनं करोति स्म। कार्येषु व्यस्तस्य रोहिदासस्य मनः सर्वदा गङ्गामातरि लीनं भवति स्म। एकस्मिन् पर्वकाले रोहिदासेन गङ्गास्नानाय गन्तुं समयः न लब्धः। अतः स्नानार्थं प्रस्थितस्य कस्यचित् ब्राह्मणस्य हस्ते नाणकमेकं निधाय मत्परतया एतत् गङ्गामात्रे समर्पणीयम् इति सः प्रार्थितवान्। ततः गङ्गातीरं गतः सः ब्राह्मणः गङ्गायै नाणकं समर्पितवान्। तदनुक्षणं सुवर्णकङ्कणसहितः कश्चन हस्तः जलस्य उपरि अदृश्यत। गङ्गामाता कङ्कणं ब्राह्मणस्य हस्ते निधाय एतत् रोहिदासाय दीयताम् इति उक्त्वा अन्तर्हिता जाता। एतद् दृष्टवती तस्मिन् ब्राह्मणे दुराशा उत्पन्ना। सः रोहिदासाय तत् कङ्कणं न दत्तवान् एव। राजगृहम् आनीय तत् विक्रेतुं प्रयत्तवान्। कङ्कणस्य दर्शनेन महाराजे सन्देहः उत्पन्नः। सः ब्राह्मणम् उद्दिश्य एतत् सदृशम् अन्यदेकं कङ्कणम् आनय इति आदिशत्। किन्तु येन केन प्रकारेण अपि सः ब्राह्मणः अन्यत् कङ्कणं प्राप्तुं न शक्तवान्। अनृतम् उक्तम् इति कारणतः दण्डनं प्राप्येत इति भीत्या सः राजगृहम् आगत्य सत्यं किम् इति अवदत्। तदा राजा रोहिदासम् आहूय भवान् गङ्गामातुः पुत्रः इत्येतत् सत्यं चेत् एतत् सदृशम् अन्यत् एकं कङ्कणम् आनीय ददातु इति आदिशत्। रोहिदासः गङ्गामातरं मनसि ध्यायन् स्वस्य समीपे पादरक्षाशुद्धीकरणनिमित्तं स्थापितस्य जलकरण्डकस्य अन्तः हस्तं प्रसारितवान्। अनुक्षणं तत्र अन्यत् कङ्कणं तेन प्राप्तम्। तत् कङ्कणं सः महाराजाय अर्पितवान्। विस्मयाविष्टः महाराजः भवान् गङ्गानदीं न अगच्छत् एव, तथापि अस्मिन् दुर्गन्धयुक्ते जले कङ्कणं कथं प्राप्तम् इति पृष्टवान्। तदा रोहिदासः अवदत्, अन्तरङ्गं यदि निर्मलं स्यात् तर्हि यत्र कुत्रापि गङ्गां द्रष्टुं शक्या इति।